श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। श्री ब्रह्मपुराणे भीष्मयुधिष्ठिरसंवादे श्री जगन्नाथसहस्रनामम्। देवदानवगन्धर्वयक्षविद्याधरोरगैः सेव्यमानं सदा चारुकोटिसूर्यसमप्रभं। देवदानवगन्धर्वयक्षविद्याधरोरगैः सेव्यमानं सदा चारुकोटिसूर्यसमप्रभं। ध्याये नारायणं देवं चतुर्वर्गफलप्रदं। जय कृष्ण जगन्नाथ जय सर्वादिनायक जयाशेष जगद्वन्द्यपादाम्बोज नमोऽस्तु ते। युधिष्ठिर उवाच यस्य प्रसादात्तु सर्वं यस्तु विष्णुपरायणः यस्तु दाता विधाता च यश्च सत्यं परो भवेत् यस्य मायामयं जालं त्रैलोक्यं सचराचरं मर्त्यांशमृगतृष्णायां भ्रामयत्यपि केवलं नमाम्यहं जगतः प्रीत्या नामानि च जगत्पतिं बृहत्या कथितं यच्च तन्मे कथय साम्प्रतं। भीष्म उवाच युधिष्ठिर महाबाहो कथयामि शृणुष्व मे जगन्नाथस्य नामानि पवित्राणि शुभानि च। मायया यस्य संसारो व्यापृतः सचराचरः यस्य प्रसादात् ब्रह्माणं सृष्ट्वा पाति च सर्वदा। ब्रह्मादिदशदिक्पालान् माया विमोहितान् खलु यस्य चेष्टावरोहश्च ब्रह्माण्डखण्डगोचरः। दयावा ममता यस्य सर्वभूतेषु सर्वगः सत्यधर्मविभूषस्य जगन्नाथस्य सर्वतः। कथयामि सहस्राणि नामानि तव चानघ अथ श्रीजगन्नाथस्य सहस्रनामस्तोत्रम् अथ विनियोगः। अस्य मातृकामन्त्रस्य वेदव्यासो ऋषिः अनुष्टुप् छन्दः। श्रीजगन्नाथो देवता भगवतः श्रीजगन्नाथस्य प्रीत्यर्थे सहस्रनामपठने विनियोगः। ध्यानं नीलाद्रौ शङ्खमध्ये शतदलकमले रत्नसिंहासनस्थं सर्वालङ्कारयुक्तं नवगणरुचिरं संयुतं चाग्रजेन भद्राया वामभागे रथचरणयुतं ब्रह्मरुद्रेन्द्रवन्द्यं वेदानां सारमीशं स्वजनपरिवृतं ब्रह्मदारु स्मरामि। श्रीभगवानुवाच चतुर्भुजो जगन्नाथः कण्ठशोभितकौस्तुभः पद्मनाभो वेदगर्भश्चन्द्रसूर्यविलोचनः जगन्नाथो लोकनाथो नीलाद्रीशपरो हरिः दीनबन्धुर्दया सिन्धुः कृपालु जनरक्षकः कम्बुपाणिचक्रपाणिः पद्मनाभो नरोत्तमः जगतां पालको व्यापी सर्वव्यापी सुरेश्वरः लोकराजो देवराजः शक्रो भूपश्च भूपतिः नीलाद्रिपतिनाथश्च अनन्तः पुरुषोत्तमः तार्क्ष्योऽध्याय कल्पतरुः विमला प्रीतिवर्धनः बलभद्रो वासुदेवो माधवो मधुसूदनः दैत्यारिपुण्डरीकाक्षो वनमाली बलप्रियः ब्रह्मा विष्णुवृष्णिवंशो
मुरारी कृष्णकेशवः श्रीरामसच्चिदानन्दो गोविन्दः परमेश्वरः विष्णुर्जिष्णुर्महाविष्णुः प्रभविष्णुर्महेश्वरः लोककर्ता जगन्नाथो महाकर्ता महायशाः महर्षिकपिलाचार्यो लोकचारी सुरो हरिः आत्मा च जीवपालश्च शूरसंसारपालकः एकोनैको मम प्रियो ब्रह्मवादी महेश्वरः द्विभुजश्च चतुर्बाहुः शतबाहुसहस्रकः पद्मपत्रविशालाक्षः पद्मगर्भपरो हरिः पद्महस्तो देवपालो दैत्यारिर्दैत्यनाशनः चतुर्मूर्तिश्चतुर्बाहुश्चतुराननसेवितः पद्महस्तश्चक्रपाणिः शङ्खहस्तो गदाधरः महावैकुण्ठवासी च लक्ष्मीप्रीतिकरः सदा विश्वनाथप्रीतितश्च सर्वदेवप्रियङ्करः विश्वव्यापी दारुरूपश्चन्द्रसूर्यविलोचनः गुब्धगङ्गोपलब्धिश्च तुलसीप्रीतिवर्धनः जगदीश श्रीनिवासः श्रीपतिश्रीगदाग्रजः सरस्वतीमूलाधारः श्रीवत्स श्रीदयानिधिः प्रजापतिभृगुपतिर्भार्गवो नीलसुन्दरः योगमाया गुणारूपो जगद्योनीश्वरो हरिः आदित्यप्रलयोद्धारी आदौ संसारपालकः कृपाविष्टपद्मपाणिरमूर्तिर्जगदाश्रयः पद्मनाभो निराकारः निर्लिप्तपुरुषोत्तमः कृपाकरजगद्व्यापी श्रीकरशङ्खशोभितः समुद्रकोटिगम्भीरो देवताप्रीतितः सदा सुरपतिर्भूतपतिर्ब्रह्मचारी पुरन्दरः आकाशवायुमूर्तिश्च ब्रह्ममूर्तिजले स्थितः ब्रह्मा विष्णुर्दृष्टिपालः परमोऽमृतदायकः परमानन्दसम्पूर्णः पुण्यदेवः परायणः धनी च धनदाता च धनगर्भो महेश्वरः पाशपाणि सर्वजीवः सर्वसंसाररक्षकः देवकर्ता ब्रह्मकर्ता वसिष्ठो ब्रह्मपालकः जगत्पतिसुराचार्यो जगद्व्यापी जितेन्द्रियः महामूर्तिर्विश्वमूर्तिर्महाबुद्धिपराक्रमः सर्वबीजार्थचारी च द्रष्टा वेदपतिः सदा सर्वजीवस्य जीवश्च गोपतिर्मरुतां पतिः मनोबुद्धिरहङ्कार कामादिक्रोधनाशनः कामदेव कामपालः कामवल्लभः शत्रुनाशी कृपासिन्धुः कृपालुः परमेश्वरः देवत्राता देवमाता भ्राता बन्धुपिता सखा बालवृत्तस्तनूरूपो विश्वकर्मा बलो बलः अनेकमूर्ति सततं सत्यवादी सताङ्गतिः लोकब्रह्म बृहद्ब्रह्म स्थूलब्रह्म सुरेश्वरः जगद्व्यापी सदाचारी सर्वभूतश्च भूपतिः दुर्गपालः क्षेत्रनाथो रतीशो रतिनायकः बली विश्वबलाचारी बलदो बलिवामनः दरः क्रासः शरच्चन्द्रः परमः परपालकः अकारादिमकारान्तो मध्योकारस्वरूपदृक् स्तुतिस्तायी सोमपाश्च स्वाहाकारस्वधाकरः मत्स्यकूर्मो वराहश्च नरसिंहश्च वामनः परशुरामो महावीर्यो रामो दशरथात्मजः देवकीनन्दनश्रेष्ठो नृहरिनरपालकः वनमाली देहधारी पद्ममाली विभूषणः मल्लिकामालधारी च जातीयूतिप्रियः सदा बृहत्पिता महापिता ब्राह्मणो ब्राह्मणप्रियः
कल्पराजककपतिर्देवेशो देववल्लभः परमात्मा बलो राज्ञां माङ्गल्यं सर्वमङ्गलः सर्वबलो देहधारी राज्ञां च बलदायकः नानापक्षिपतङ्गानां पावनः परिपालकः वृन्दावनविहारी च नित्यस्थलविहारकः क्षेत्रपालो मानवश्च भुवनो भवपालकः सत्वं रजस्तमो बुद्धिरहङ्कारपरोऽपि च आकाशङ्गरविः सोमो दरिद्रीधरणीधरः निश्चिन्तो योगनिद्रश्च कृपालु देहधारकः सहस्रशीर्षा श्रीविष्णुर्नित्यो जिष्णुर्निरालयः कर्ता हर्ता च धाता च सत्यदीक्षादिपालकः कमलाक्ष स्वयंभूतः कृष्णवर्णो वनप्रियः कल्पद्रुमपादपारिः कल्पकारी स्वयं हरिः देवानां च गुरुः सर्वदेवरूपो नमस्कृतः निगमागमचारी च कृष्णगम्य स्वयं यशः नारायणो नराणां च लोकानां प्रभुरुत्तमः जीवानां परमात्मा च जगद्वन्द्यपरो यमः भूतावासो परोक्षश्च सर्ववासी चराश्रयः भागीरथीमनो बुद्धिर्भवं मृत्युपरिस्थितः संसारप्रणयी प्रीतः संसाररक्षकः सदा नानावर्णधरो देवो नानापुष्पविभूषणः नन्दध्वजो ब्रह्मरूपो गिरिवासी गणाधिपः मायाधरो वर्णधारी योगीश श्रीधरो हरिः महाज्योतिर्महावीर्यो बलवांशबलोद्भवः भूतकृद्भवनो देवो ब्रह्मचारी सुराधिपः सरस्वती सुराचार्यः सुरदेवसुरेश्वरः अष्टमूर्तिधरो रुद्र इच्छामूर्तिपराक्रमः महानागपतिश्चैव पुण्यकर्मा तपश्चरः दिनपो दीनपालश्च दिव्यसिंहो दिवाकरः अनभोक्ता सभोक्ता च हविर्भोक्ता परोपरः मन्त्रदो ज्ञानदाता च सर्वदाता परो हरिः परर्धि परधर्मा च सर्वधर्मनमस्कृतः क्षमादश्च दयादश्च सत्यदः सत्यपालकः कंसारिकेशिनाशी च नाशनो दुष्टनाशनः पाण्डवप्रीतिदश्चैव परमः परपालकः जगद्धाता जगत्कर्ता गोपगोवत्सपालकः सनातनो महाब्रह्म फलदः कर्मचारिणां परमः परमानन्दः परर्धि परमेश्वरः शरणः सर्वलोकानां सर्वशास्त्रपरिग्रहः धर्मकीर्तिर्महाधर्मो धर्मात्मा धर्मबान्धवः मनःकर्ता महाबुद्धिर्महामहिमदायकः भूर्भुवस्वो महामूर्तिः भीमो भीमपराक्रमः पत्यभूतात्मको देवः पत्यमूर्तिपरात्परः विश्वाकारो विश्वगर्भः सुरामन्दो सुरेश्वरः भुवनेश सर्वव्यापी भवेश भवपालकः दर्शनीयश्चतुर्वेदः शुभाङ्गो लोकदर्शनः श्यामलः शान्तमूर्तिश्च सुशान्तश्चतुरोत्तमः सामप्रीतिश्च ऋक्प्रीतिर्यजुषोतर्वणप्रियः श्यामचन्द्रश्चतुर्मूर्तिश्चतुर्बाहुश्चतुर्गतिः महाज्योतिर्महामूर्तिर्महाधामा महेश्वरः अगस्तिर्वरदाता च सर्वदेवपितामहः प्रह्लादस्य प्रीतिकरो ध्रुवाभिमानतारकः मण्डितस्तुतनुर्धाता साधुभक्तिप्रदायकः ओङ्कारश्च परं ब्रह्म निरालम्बनो हरिः
सद्गति परमोहंसो जीवात्मा जननायकः मनश्चिन्त्यश्चित्तहारी मनोज्ञश्चापदारकः ब्राह्मणो ब्रह्मजातीनाम् इन्द्रियाणां गतिप्रभुः त्रिपादादूर्ध्वसम्भूतो विराट् चैव सुरेश्वरः परात्परः परस्परः पादः पद्मस्तः कमलासनः नानासन्देहविषयस्तत्त्वज्ञानाभिनिर्वृतः सर्वज्ञश्च जगद्बन्धुर्मनोज्ञज्ञातकारकः मुखसम्भूतविप्रस्तु वाहसम्भूतराजकः ऊरो वैश्यपदो भूतः शूद्रो नित्योपनित्यकः ज्ञानी मानी वर्णदश्च सर्वदः सर्वभूषितः अनादिवर्णसन्देहो नानाकर्मोपरिस्थितः शुद्धादिधर्मसन्देहो ब्रह्मदेहस्मिताननः शम्बरारिर्वेदपतिः सुकृतः सत्त्ववर्धनः सकलं सर्वभूतानां सर्वदाता जगन्मयः सर्वभूतहितैषी च सर्वप्राणिहिते रतः सर्वदा देहधारी च भटुगः सदा सर्वकर्मविदाता च ज्ञानतः करुणात्मकः पुण्यसम्पत्तिदाता च कर्ता हर्ता तथैव च सदा नीलाद्रिवासी च नतास्यश्च पुरन्दरः नरो नारायणो देवो निर्मलो निरुपद्रवः ब्रह्मा शम्भुसुरश्रेष्ठः कम्बुपाणिर्बलोऽर्जुनः जगद्धाता चिरायुश्च गोविन्दो गोपवल्लभः देवो देवो महाब्रह्म महाराजो महागतिः अनन्तो भूतनाथश्च अनन्तभूतसम्भवः समुद्रपर्वतानां च गन्धर्वाणां तथाश्रयः श्रीकृष्णो देवकी पुत्रो मुरारिर्वेणुहस्तकः जगत्स्थायी जगद्व्यापी सर्वसंसारभूतिदः रत्नगर्भो रत्नहस्तो रत्नाकरसुतापतिः कन्दर्परक्षाकारी च कामदेवपितामहः कोटिभास्करसञ्ज्योतिः कोटिचन्द्रसुशीतलः कोटिगन्धर्पलावण्यः काममूर्तिर्बृहत्तपः मधुरापुरवासी च द्वारिको द्वारिकापतिः वसन्तऋतुनाथश्च माधवप्रीतितः सदा श्यामबन्धुर्गणश्यामो गणागणसमद्युतिः अनन्तकल्पवासी च कल्पसाक्षी च कल्पकृत् सत्यनाथः सत्यचारी सत्यवादी सदा स्थितः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्युगपतिर्भवः रामकृष्णो युगान्तश्च बलभद्रो बलो बली लक्ष्मीनारायणो देवः शालग्रामशिलाप्रभुः प्राणोपानसमानश्चो दानव्यानौ तथैव च पञ्चात्मा पञ्चतत्त्वं च शरणागतपालकः यत्किञ्चित् दृश्यते लोके तत्सर्वं जगदीश्वरः जगदीशो महद्ब्रह्म जगन्नाथाय ते नमः जगदीशो महद्ब्रह्म जगन्नाथाय ते नमः जगदीशो महद्ब्रह्म जगन्नाथाय ते नमः। अथ श्रीजगन्नाथसहस्रनाम माहात्म्यम् एवं नाम सहस्रेण स्तवोऽयं पठ्यते यदि पाठं पाठयते यस्तु शृणुयादपि मानवः सहस्राणां शतेनैव यज्ञेन परिपूज्यते यत्पुण्यं सर्वतीर्थेषु वेदेषु च विशेषतः तत्पुण्यं कोटिगुणितम् अचिराल्लभते नरः जगन्नाथस्य नामानि पुण्यानि सफलानि च विद्यार्थी लभते विद्यां योगार्थी योगमाप्नुयात् कन्यार्थी लभते कन्यां जयार्थी लभते जयं कामार्थी लभते कामं पुत्रार्थी लभते सुतं क्षत्रियाणां प्रयोगेन सङ्ग्रामे जयतः सदा वैश्याणां सर्वधर्मः
स्यात् शूद्राणां सुखमेधते साधूनां पठतो नित्यं ज्ञानदफलदस्तथा नापवादं न दुःखं च कदा च लभते नरः सर्वसौख्यं फलं प्राप्य चिरञ्जीवी भवे नरः शृणु राजन् महाबाहो महिमानं जगत्पतेः यस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते शृणु राजन् महाबाहो महिमानं जगत्पतेः यस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते जगन्नाथं लोकनाथं पठते यः सदा शुचिः कलिकालोद्भवं पापं तत्क्षणात् तस्य नश्यति जगन्नाथं लोकनाथं पठते यः सदा शुचिः कलिकालोद्भवं पापं तत्क्षणात् तस्य नश्यति इति श्रीजगन्नाथसहस्रनामं समाप्तं कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः श्रीमते निगमान्तमहादेशिकाय नमः अस्मद्गुरुभ्यो नमः।